जय श्री कृष्ण मित्रों, भक्ति ज्ञान त्योहार चैनल। आजना विडियोमां आपणे सांभळीशुं द्वादश ज्योतिर्लिंग स्तोत्र, जे शिवरात्रिना दिवसे तमे खास सांभळशो। तो चालो शुरू करीए। ओम सौराष्ट्र देशे विशदे रम्ये ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विबुधातिसङ्गे तुलान्द्रितुङ्गे पिमुदावसन्तं तम् अर्जुनं मल्लिकपूर्वमेकं नमामि संसारसमुद्रसेतुं। नमामि संसारसमुद्रसेतुम्। अवन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थं वन्दे महाकालमहासुरेशं। वन्दे महाकालमहासुरेशं। कावेरिकानर्मदयोपवित्रे समागमे सज्जनतारणाय सदैव मान्धा त्रिपुरे वसन्तम् ओंकारमीशं शिवमेकमीडे। ओंकारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रज्वलिकानिधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। श्रीवैद्यनाथं तमहं नमामि। याम्ये सदङ्गे नगरे तिरम्ये विभूषिताङ्गं विविधैष्वभोगे सद्भक्तिमुक्ति प्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये। श्रीनागनाथं शरणं प्रपद्ये। महाद्रिपार्श्वे च तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैर्यक्षमहोरगाढ्ये केदारमीशं शिवमेकमीडे। केदारमीशं शिवमेकमीडे। सह्याद्रिशीर्षे विमले वसन्तं गोदावरीनी
पवित्रदेशे यद्दर्शनात् पातकमप्सुनाशं प्रयाति तन्त्र्यं भगमीशमीडे प्रयाति तन्त्र्यं भगमीशमीडे सुताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यं नियतं नमामि रामेश्वरं चं नियतं नमामि। यं डाकिनीशा किनिकासमाजे निषेव्यमाणं पिशिताशनैश्च सदैव भीमा द्विपदप्रसिद्धं तं शङ्करं भक्तहितं नमामि तं शङ्करं भक्तहितं नमामि। सानन्दमानन्दवने वसन्तम् आनन्दगन्धं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। इलापुरेरं यविशालकेऽस्मिन् समुल्लसन्तं च जगद्वरेण्यं वन्दे महोदारतरस्वभावं कृष्णेश्वराख्यं शरणं प्रपद्ये कृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मयद्वादशलिङ्गकानां शिवात्मनां प्रोक्तमदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तदालोक्य निजं भजे च फलं तदालोक्य निजं भजे च। इति श्री द्वादश ज्योतिर्लिंग स्तोत्र संपूर्ण। મિત્રો જો તમને મારો આ વિડીયો ગમ્યો હોય તો મારા વિડીયોને લાઈક શેર અને સબસ્ક્રાઇબ કરવાનું ભૂલતા નહીં। ઓમ નમઃ શિવાય।